गतकक्ष्यायाः श्लोकं पुनः स्मृत्वा अग्रे गच्छामः। सन्त्यन्येऽपि बृहस्पतिप्रभृतयः सम्भाविताः पञ्चशाः तान् प्रत्येष विशेषविक्रमरुचिराहुर्न वैरायते द्वावेव ग्रसते दिवाकरनिशा प्राणेश्वरो भास्वरौ भ्रातः पर्वणि पश्यदानवपतिः शीर्षावशेषाकृतिः। अत्र यद्यपि बृहस्पति इत्यादयः अनेके ग्रहाः सन्ति, राहोः विशेषवैरम् एतेषु न भवति, परन्तु द्वौ भास्वरौ इत्युक्ते ययोः भास्वरता भाः अस्ति, प्रकाशः अस्ति, तयोरेव तावत् पीडनम्। अतः सोऽपि कथयति, कः अस्माकं भर्तृहरिः अपि तस्मिन् काले भ्रातः इति शब्दः वदति। अस्माकम् आधुनिककाले ब्रो इति कथयामः किल, तादृशः प्रयोगः अत्रापि विद्यते। भ्रातः, ओ ब्रदर् इत्यस्मिन् अर्थे। पर्वणि पश्य दानवपतिः शीर्षावशेष आकृतिः। यद्यपि सः शीर्षामात्रं वर्तते आकृतिः यस्य, यद्यपि तस्य शीर्षामात्रम् आकृतिः, तथापि सः पर्वदिनेषु एतस्य चन्द्रस्यापि ग्रसनं करोति, सूर्यस्यापि ग्रसनं करोति। अत्र विशेषः अस्माभिः चिन्तनीयः। आर्यभटः, वराहमिहिरादयः सर्वेपि अवश्यं कथयन्ति राहुः इति कश्चन ग्रहः इति नास्ति, केतुरित्यपि ग्रहः नास्ति इति ते अवश्यं ज्योतिष्यशास्त्रानुसारेण वदन्ति। परन्तु अस्माभिः चिन्तनीयं किमिति, कथमिव एवं राहुकेतोः कल्पनम् इति सर्वमपि। तद् वैज्ञानिकं वा इत्यपि प्रश्नः कदाचित् भविष्यति। कदाचित् ममापि भ्रमः कश्चन जायते एव। इदानीं गुरु शनि एतयोः संयोगः दृष्टः। संयोगः नाम एकस्मिन्नेव गृहे स्तः इति विशेषः एकत्र। इदानीं द्वावपि मकरराशौ एव स्तः। अग्रे इतोपि 4 ग्रहाः तत्रैव आगत्य प्रविशन्ति। सामान्यरूपेण चन्द्रस्य तु प्रतिदिनमेव एकैकं गृहं प्रविश्य प्रायः अग्रे गच्छति सः, एकैकं नक्षत्रं प्रविशति सः। दिनत्रयाभ्यन्तरे सः एकं राशिम् अतिरिच्य अग्रे गच्छत्येव, अतिक्रम्य अग्रे गच्छत्येव। प्रायः फेब्रवरी 11 दिनाङ्के तदा अमावास्या वर्तते। तस्मिन् दिवसे षड्ग्रहकूटः दृश्यते आकाशे। एते सर्वेपि षड्ग्रहाः रविः, बुधः, शुक्रः, चन्द्रः, गुरुः, शनिश्च सर्वेपि मकरराशावेव भूत्वा एकस्मिन् दिवसे षड्ग्रहकूटम् आरचयन्ति। अवशिष्टः एक एव नाम कुजः। स तु राहुना साकं प्रवर्तते तेषु दिवसेषु। उत्पाताः तु निश्चिताः इति केचन कथयन्ति, परन्तु विशिष्टः अस्माभिः ज्ञातव्यः, चिन्तनीयश्च। यदुक्तमस्ति एते सर्वेपि एकस्मिन्नेव वर्तते इति, एकस्मिन्नेव स्थाने वर्तन्ते इति वैज्ञानिकाः अपि कथयन्ति। एतस्मिन्नेव स्थाने सन्ति इति शास्त्रकाराः अपि कथयन्ति। तत्र गुरुः इत्युक्ते तत्र कश्चन देवता, सः देवानां गुरुः इत्येव बृहस्पतेः नाम। सः शनैः चरति इति कारणेन सः शनैश्चरः तत्रैव। दानवानां गुरुः अपि शुक्रः एव, सोऽपि आकाशे विद्यमानग्रहः कश्चन। बुधस्तु साक्षात् बुद्ध्यधिपतिः वर्तते, सोऽपि तत्र वर्तते एव। रविस्तु ग्रहाधिपतिः। एवं कथम् एतयोः संयोगः? आकाशे पश्यामश्चेत् विशेषः वर्तते एव इत्युक्ते अत्र विचारः करणीयः अस्ति। कश्चन सम्बन्धः वर्तते एव सर्वेषामपि। आङ्ग्लभाषायां वयं सामान्यतः कथयामः किमिति, देयर इस् ए मिस्सिंग लिंक। एतेषां संयोगः कश्चन आसीत्, इदानीं तत् क्वचित् विनष्टः।
अस्माभिः सः मिस्सिङ्ग् लिङ्क् यदस्ति तस्य अन्वेषणं करणीयम्। इदानीं कालः पक्वः अस्ति, अतः एतेषां सर्वेषामपि सम्बन्धः कीदृशः इत्येव अस्माकं चिन्तनम् अग्रिमेषु दिवसेषु भवतु इति उक्त्वा, पर्वदिवसस्य इत्युक्ते तत्र अमावास्याविषये वा भवतु अथवा पूर्णिमायाः विषये वा भवतु, एवं वर्तते जगत्। बहुकालादेव एवं विचाराः उक्ताः सन्ति। तद् वयम् अद्य भिन्नरूपेण शृण्वन्तः आस्मः इति अहो दौर्भाग्यमेव। अतः इदानीं पुनः अन्यः तादृश एव श्लोकः वर्तते अत्र। कोऽपि मत्साकं पठति चेत् वरम्। वहति भुवनश्रेणीं शेषः फणाफलस्थिताम्। वहति भुवनश्रेणीं शेषः फणफलस्थिताम्। फणाफलस्थिताम्। कमठपतिना मध्ये पृष्ठं सदा च धार्यते। कमठपतिना मध्ये पृष्ठं सदा च धार्यते। तमपि कुरुते क्रोधाधीनं पयोधिरनादरात्। तमपि कुरुते क्रोधाधीनं पयोधिरनादरात्। अहह महतां निस्सीमानश्चरित्रविभूतयः। अहह महतां निस्सीमानश्चरित्रविभूतयः। कोऽपि व्याकरणं वक्तुं शक्नोति वा? वहति, वह धातुः, लट्लकार प्रथमपुरुष एकवचनं। भुवनस्य श्रेणिः, तां भुवनश्रेणीं, श्रेणीं। शेषः फणाफलस्थितां, फणाफलस्थितां भुवनश्रेणीं शेषः वहति। फणा नाम वयं सर्वेपि जानीमः, पञ्चफणाः इति। सः पञ्चमुखी सर्पः भवति चेत् फणा नाम सामान्यतः तस्य आङ्ग्लभाषायां हुड्, हेडे इति शब्दः। फणाफलस्थितां, तस्य शेषः, शेषः नाम आदिशेषः, सः स्वस्य फणस्य उपरि स्थितां भुवनश्रेणीं वहति। सः सर्वमपि धरते। फणे विद्यमानं फलं वा इति भुवनश्रेणीं सः बहु आदरेण, बहु गौरवेण वहति। कः? नागः, शेषः। कमठपतिना मध्ये पृष्ठं सदा धार्यते। तत्र पुनः एषः कमठपतिः, कमठ नाम कूर्मः, कूर्माणां पतिः, अत्र कूर्मावतारस्य विशेषः सः। तेन मध्ये, तस्य पृष्ठस्य मध्यभागे सदा च धार्यते इयं सर्पः, अयं सर्पः। इत्युक्ते प्रथमं कमठपतिः, पतिः, तस्योपरि सर्पः, तस्योपरि पुनः भूमिः। तत्पुनः चिन्तयन्तु, तमपि कमठपतिमपि तावत् क्रोध अधीनं, क्रोधः यस्मिन् वर्तते, क्रोध अधीनम् इति स्यात्। तत्र क्रोध इत्युक्ते पुनः अत्र क्रोधो नाम पुनः कूर्मः इत्येव अर्थः। तमपि क्रोध अधीनं पयोधिः अनादरात् कुरुते इत्युक्ते अत्र येनमपि महासमुद्रः, अनादरात् नाम बहु गौरवेण स्वीकरोति इति नाम। सामान्यतः स्वीकरोति, सामान्यतः तद्वहति तावदेव। अत्र कविः कथयति अग्रे, अहः महतां निस्सीमानः चरित्रविभूतयः। चरित्रविभूतयः नाम स्वस्य चरित्रेण ये विभूतयः अभूवन्, विशिष्टतया भूयते अनेन इति विशिष्टभूतयः।
अथवा विभूतयः। विभूतिः विशिष्टा भूतिः। भूतिः नाम भूधातुः थिन् प्रत्ययः। अस्माकं ज्ञानमस्ति इति पुनः स्मारणञ्च। कृदन्ताः तावत् संस्कृतस्य अत्यन्तं विशिष्टं योगदानं। ते क्रियापदस्यापि कर्म कुर्वन्ति, नामपदस्यापि विशेषणपदस्यापि कर्म कुर्वन्ति। न एतद् अवकाशः नैव एतादृशः कश्चन अवकाशः अन्यासु भारतीय वा अन्यासु विदेशीषु वा भाषासु। अतः अस्माभिः अत्र ज्ञातव्यः विचारः यत् अत्र पश्यन्ति चेत् वयम् अस्मात् तद् ज्ञातुं शक्नुमः। कृदन्तः इत्यत्र पुनः क्ता प्रत्ययः इत्यस्ति भूतकृदन्तः। तत् सामान्यकर्मणि रूपेणापि भवितुमर्हति, तथैव एवमेव कर्तरीरूपेणापि भवितुमर्हति। तथैव पुनः एतस्य क्तवतु प्रत्ययः सामान्यतः एतस्य प्रयोगः एतस्मिन्नेव वर्तते। कुत्र अस्माकं कर्तरीप्रयोगे केवलं वर्तते। अग्रे गच्छामश्चेत् शत्रुशानस्तु वर्तमानकृदन्ते स्तः। अग्रे पुनः यत्प्रत्ययस्य तु पुनः रूपत्रयं त्रिषु लिङ्गेष्वपि। तदनन्तरं तु वयं जानीमः त्वाप्रत्ययस्य तथा तुमन् प्रत्ययस्यापि। त्वाप्रत्ययस्य सहोदरः कश्चन अस्ति, तस्य नाम ल्यप् इति। एतैः साकं पुनः अन्येपि केचन प्रत्ययाः सन्ति। यथा प्रथमः नाम ल्युट् प्रत्ययः। ल्युट् प्रत्ययः सामान्यतः तद् क्रियां वदति तावदेव। गच्छति इत्यत्र गमनं, तथैव मनुते इत्यत्र मननं, मन्ये इत्यत्र मननं, तथैव ध्यायति इत्यस्य ध्यानं। तथा सर्वेपि ल्युट् प्रत्ययरूपाणि नपुंसकलिङ्गान्तानि भवन्ति। तत्साकं तत् कर्म किं भवति इति वदन्ति तावदेव। अतः विशिष्टः प्रयोगः। खादति खादनं, पिबति पानं, तरति तरणं, हरति हरणम्, उत्हरति उद्धरणम्। इदानीम् उद्धरणं करोति, तरणं करोति, वचनं करोति, एवं सर्वमपि वक्तुं शक्नुमः वयं। तत्साकं पुनः तदेव विचारम् अन्यस्मिन् प्रत्ययेपि उक्तः भवति। यथा गतिः। गतिः नाम गमनमित्येव अर्थः। तत्र गतिं करोति इति वक्तुं न शक्नुमः तावदेव। तस्य गतिः इत्युक्ते तस्य गमनम् इत्येव अर्थः। एवं यत्र यत्र धातुः दृश्यते, यत्र यत्र इकारान्तः भवति, तत्र सर्वत्रापि क्थिन् प्रत्ययः इति कश्चन कृत् प्रत्ययः अस्ति इति वयं जानीमः। थिन् साकम् इतोपि अन्ये केचन प्रत्ययाः सन्ति। यदा भवति तदा वदामः। इदानीं गतिः, मतिः, रुचिः, त्रुटिः, एवं सर्वेपि शब्दाः यत्र यत्र क्रियासूचक धातुः वर्तते, ते सर्वेपि स्त्रीलिङ्गान्तशब्दाः। भूतिः इति शब्दः अपि स्त्रीलिङ्गशब्दः एव। अस्माकं विभूतिः इति वयं मस्तके ललाटे धरामः किल। तत्र विशिष्टा भूतिः इत्युक्ते भूतिः इत्युक्ते सम्पत् इत्यर्थः। अतः तत् भस्म यद्यपि तद् विशिष्टमिति अस्माकं चिन्तनं, तद् विशिष्टसम्पत्, विशिष्टा सम्पत् इति अस्माकं मनसि। अत्र विभूतयः इत्यस्मिन् अर्थे विभूतिः इति शब्दस्य अत्र विभूतिः यस्य अस्ति सः विभूतिः इत्यस्मिन् अर्थे एव तत्र पुनः विशिष्टा भूतिः यस्य अस्ति सः विभूतिः इत्यस्मिन् अर्थे निस्सीमानः चरित्र विभूतयः विभूतिजनानां चरित्रमेव अत्यन्तं सीमातीतं भवति
महतां जनानां, महतां श्रेष्ठानां सज्जनानां ज्ञानिनां चरित्रं, तेषां विशिष्टा सम्पत् सर्वमपि मर्यादातीतं भवति, इतोपि अतिरिच्यते अन्यानपि इति अत्र कथयति। कस्य अत्र विचारः नाम प्रथमं शेषः, तदनन्तरम् अस्य कमठः, कमठः नाम यथा उक्तं मया कूर्मः, कूर्मस्यापि इतोपि विशेषतया सागरः। यद्यपि सागरः पूर्णतया लवणयुक्तः अस्ति तथापि सः एतत् सर्वमपि करिष्यति, करोति च। कश्चन महाजनः अस्मिन् विषये उक्तवान् अस्ति। तत्र पर्जन्यादन्नसम्भवः इति वर्तते किल। तत् पर्जन्यस्य विशेषता का इति प्रश्ने सति ते महोदयाः एवम् उक्तवन्तः। इदानीं वयं सर्वेपि जानीमः एव, वृष्टिः भविष्यति इति कारणेनैव भूमौ जगत् चलति अथवा अत्र हरिद् वर्तते इत्यादिकं सर्वमपि वयं जानीमः। सर्वेपि सूर्यः अस्ति इति कारणेन इति कथयन्ति, तत्र सन्देहः नास्ति। परन्तु विना जलं जीवितुं न शक्यते। यतोहि इदानीं सर्वेषामपि वैज्ञानिकानाम् अन्वेषणं किं वर्तते, वीनस् मध्ये शुक्रग्रहे जलमस्ति वा, तत्र विद्यमानेषु मेघेषु प्रायः जलं स्यात्। तत्र चन्द्रग्रहे, चन्द्र उपग्रहे तु जलमस्ति एव इति इदानीं सर्वे पुनः कुजग्रहे पुनः तद्वर्तते एव, तत्र दृश्यते एव इति सर्वेपि कथयन्तः सन्ति। सूर्यस्य प्रकाशः तेष्वपि प्रदेशेषु पतत्येव, परन्तु तत्र जलं नास्ति इति कारणेन नास्ति कश्चन अवकाशः जीवस्य कृते। परन्तु भूमौ प्रकाशः अपि अस्ति, जलमपि अस्ति। तज्जलं सः सूर्यः आहरति, तत् पुनः वृष्टिरूपेण ददाति। सः जलः अस्माकं कृते जीवः। जीवजलम् इत्येव तन्निमित्तं कथनं। तत् जीवः विशिष्टतया वयं चिन्तयामश्चेत् तज्जीवः किं करोति, अस्माकम् इतोपि उज्जीवयति। अतः तैत्तरीयोपनिषदि एव उक्तमस्ति किमिति, आकाशाद्वायुः, वायोरग्निः, अद्भ्यः पृथिवी, पृथिव्यामोषधयः, ओषधीभ्योऽन्नम्, अन्नात् पुरुषः। अत्र तस्य उदाहरणं कुतः इति प्रश्ने सति अत्र प्रथमं भूमिं कः धरते, प्रथमं शेषः धरते। तं शेषं कः धरते, सः कूर्मः धरते। सः कूर्मः कस्य अधीनः अस्ति नाम पयोधिः। पयोधिः नाम समुद्रसागरः। पयोधिः सर्वमपि विना कष्टं सर्वमपि सहते, फणिमपि सहते, भुवनमपि सहते, तथैव क्रोढमपि सहते, सोऽपि वर्तते। एवं वयमपि सागराः इव भवेम। किमिति, कष्टान् सहेम, कष्टाम् अस्माकं कष्टानि यानि भवन्ति तेषां सर्वेषामपि सहनं भवतु। द्वितीयं नाम अस्माकं व्यक्तिगत गुणदोषाः भवन्ति, तान् सर्वानपि वयं, तेषां सर्वेषामपि वयं सहनं कुर्मः। अन्येषां जनानां पीडनं भवति, निष्पीडनं जायते, कालेन तु सर्वदा पीड्यमानाः जनाः वयं। तत्रापि वयं किं कुर्मः नाम अवश्यं तत्सर्वमपि तेषां सर्वेषु सहनं कुर्मः। यदि शक्यते एतैः साकम् अस्माकं व्यक्तिगत अभिलाषाः याः भवन्ति तेषामपि सहनं कृत्वा वयमपि समुद्र इव, सागराः इव महाजनाः भवेम। संस्कृतमपि वदन्तः, संस्कृतम् अवगच्छन्तः,
संस्कृतं प्रसारयन्तः संस्कृतस्य कृते एव जीवन्तः वयमपि महाजनाः भवेम। तदा अस्माकमपि निस्सीमानश्चरित्रविभूतयः महतामिति यद्वर्तते, महताम् एवं विचाराः ये सन्ति, अस्माकमपि तथैव भविष्यति इति उक्त्वा अहं मम वचनेभ्यः विरामं दास्यामि। यदि यस्य कस्यापि सन्देहः कृपया प्रष्टुमर्हन्ति, नो चेत् कक्षां समापयामः इति विचारः।